श्रीगणेशं महावीर्यं शम्भुपुत्रं दयानिधिं वन्दे सिद्धिप्रदं देवं भक्ताभीष्टफलप्रदम्। वक्रतुण्डं महाकायं नीलकण्ठप्रियात्मजं शिवपादार्चनरतं सर्वविघ्नविनाशकम्। नमः शिवाय शान्ताय चन्द्रशेखरधारिणे गङ्गाधराय देवाय भक्तानुग्रहकारिणे गौरीनाथं महेशानं त्रिलोकेशं कृपानिधिं गणनाथसमायुक्तं वन्दे मोक्षप्रदायकम्। शम्भुं गणपतिं देवं मातरं पार्वतीं शुभाम् एकभावेन यो ध्यायेत् तस्य सिद्धिर्न संशयः। सिन्दूरारुणवक्त्रं तं मोदकप्रियमेव च शिवहृद्यानन्ददातारं वन्दे विघ्नविनाशकम्। त्रिनेत्रं वृषभारूढं नागयज्ञोपवीतिनं डमरुनादसन्तुष्टं नित्यं शम्भुमुपास्महे। गणेशः शिवसङ्गी च भक्तपालनतत्परः यस्य स्मरणमात्रेण दुःखजालं प्रणश्यति। कैलासशिखरे रम्ये देवदेवं महेश्वरं गणनाथसमायुक्तं भजे भक्तिपरायणः। शिवगणेशौ करुणाकरौ भक्तवत्सलविग्रहौ विद्यां बुद्धिं शुभं सौख्यं ददातां मे दिने दिने। भस्माङ्गरागभूषं तं नागहारविभूषितं गणनाथेन सहितं शम्भुं वन्दे कृपानिधिम्। लम्बोदरं महाप्राज्ञं गौरीहृदयनन्दनं शिवभक्ति परं देवं नित्यं वन्दे गणाधिपम्। शिवशक्ति समायुक्तौ लोकमङ्गलकारकौ गणेश शम्भो देवौ तौ पालयेतां ममानिशम्। यत्र शम्भुः सदा देवो यत्र विघ्नेश्वरः प्रभुः तत्र सिद्धिर्ध्रुवा लक्ष्मी शान्तिरानन्द एव च। गणेश शिववन्दनां भक्त्या यः श्रद्धयान्वितः पठे शृणोति नित्यं स्यात् तस्य कल्याणमक्षयम्। शिवं देवं वन्दे भक्तवत्सलौ ययो कृपाकटाक्षेण सिद्धिर्भवति नित्यशः कर्पूरगौरदेहं तं गजाननमनुत्तमम्। एकचित्तेन यो ध्यायेत् तस्य सौख्यं विवर्धते। शूलपाणिं कृपामूर्तिं सिद्धिबुद्धिप्रदायकं गणेश शिव संयुक्तं हृदि नित्यं भजाम्यहम्। कैलासनिलयं शम्भुं मूषकवाहनं प्रभुं भक्तरक्षापरो नित्यं वन्दे देवोदयानिधि। शिवगणेशयोर्भक्त्या गीयते या शुभा स्तुतिः सा ददातु सुखं शान्तिम् आयुरारोग्यसम्पदः। इयं गणेश शिववन्दना भक्तिभावसम्बन्धिता श्रद्धया कीर्तिता नित्यं मङ्गलं सर्वदा।
ददात्। श्रीगणेशं महावीर्यं शम्भुपुत्रं दयानिधिं वन्दे सिद्धिप्रदं देवं भक्ताभीष्टफलप्रदम्। वक्रतुण्डं महाकायं नीलकण्ठप्रियात्मजं शिवपादार्चनरतं सर्वविघ्नविनाशकम्। नमः शिवाय शान्ताय चन्द्रशेखरधारिणे गङ्गाधराय देवाय भक्तानुग्रहकारिणे। गौरीनाथं महेशानं त्रिलोकेशं कृपानिधिं गणनाथ समायुक्तं वन्दे मोक्षप्रदायकम्। शम्भुं गणपतिं देवं मातरं पार्वतीं शुभाम् एकभावेन यो ध्यायेत् तस्य सिद्धिर्न संशयः। सिन्दूरारुणवक्त्रं तं मोदकप्रियमेव च शिवहृद्यानन्ददातारं वन्दे विघ्नविनाशकम्। त्रिनेत्रं वृषभारूढं नागयज्ञोपवीतिनं डमरुनादसन्तुष्टं नित्यं शम्भुमुपास्महे। गणेशः शिवसङ्गी च भक्तपालनतत्परः यस्य स्मरणमात्रेण दुःखजालं प्रणश्यति। कैलासशिखरे रम्ये देवदेवं महेश्वरं गणनाथ समायुक्तं भजे भक्तिपरायणः। शिवगणेशौ करुणाकरौ भक्तवत्सलविग्रहौ विद्यां बुद्धिं शुभं सौख्यं ददातां मे दिने दिने। भस्माङ्गरागभूषं तं नागहारविभूषितं गणनाथेन सहितं शम्भुं वन्दे कृपानिधिम्। लम्बोदरं महाप्राज्ञं गौरीहृदयनन्दनं शिवभक्ति परं देवं नित्यं वन्दे गणाधिपम्। शिवशक्ति समायुक्तौ लोकमङ्गलकारकौ गणेश शम्भुदेवौ तौ पालयेतां ममानिशम्। यत्र शम्भुः सदा देवो यत्र विघ्नेश्वरः प्रभुः तत्र सिद्धिर्ध्रुवा लक्ष्मी शान्तिरानन्द एव च। गणेश शिववन्दनां भक्त्या यः श्रद्धयान्वितः पठे शृणोते नित्यं स्यात् तस्य कल्याणमक्षयम्। शिवं देवं वन्दे भक्तवत्सलौ ययो कृपाकटाक्षेण सिद्धिर्भवति नित्यशः कर्पूरगौरदेहं तं गजाननमनुत्तमम्। एकचित्तेन यो ध्यायेत् तस्य सौख्यं विवर्धते। शूलपाणिं कृपामूर्तिं सिद्धिबुद्धिप्रदायकं गणेश शिव संयुक्तं हृदि नित्यं भजाम्यहम्। कैलासनिलयं शम्भुं मूषकवाहनं प्रभुं भक्तरक्षापरो नित्यं वन्दे देवो दयानिधि। शिवगणेशयोर्भक्त्या गीयते या शुभा स्तुतिः सा ददातु सुखं शान्तिम् आयुरारोग्यसम्पदः। इयं गणेश शिववन्दना
भक्तिभावसम्मन्विता श्रद्धया कीर्तिता नित्यं मङ्गलं सर्वदा ददात्। श्रीगणेशं महावीर्यं शम्भुपुत्रं दयानिधिं वन्दे सिद्धिप्रदं देवं भक्ताभीष्टफलप्रदम्। वक्रतुण्डं महाकायं नीलकण्ठप्रियात्मजं शिवपादार्चनरतं सर्वविघ्नविनाशकम्। नमः शिवाय शान्ताय चन्द्रशेखरधारिणे गङ्गाधराय देवाय भक्तानुग्रहकारिणे गौरीनाथं महेशानं त्रिलोकेशं कृपानिधिं गणनाथसमायुक्तं वन्दे मोक्षप्रदायकम्। शम्भुं गणपतिं देवं मातरं पार्वतीं शुभाम् एकभावेन यो ध्यायेत् तस्य सिद्धिर्न संशयः। सिन्दूरारुणवक्त्रं तं मोदकप्रियमेव च शिवहृद्यानन्ददातारं वन्दे विघ्नविनाशकम्। त्रिनेत्रं वृषभारूढं नागयज्ञोपवीतिनं डमरुनादसन्तुष्टं नित्यं शम्भुमुपास्महे। गणेशः शिवसङ्गी च भक्तपालनतत्परः यस्य स्मरणमात्रेण दुःखजालं प्रणश्यति। कैलासशिखरे रम्ये देवदेवं महेश्वरम् गणनाथसमायुक्तं भजे भक्तिपरायणः। शिवगणेशौ करुणाकरौ भक्तवत्सलविग्रहौ विद्यां बुद्धिं शुभं सौख्यं ददातां मे दिने दिने। भस्माङ्गरागभूषं तं नागहारविभूषितं गणनाथेन सहितं शम्भुं वन्दे कृपानिधिम्। लम्बोदरं महाप्राज्ञं गौरीहृदयनन्दनं शिवभक्ति परं देवं नित्यं वन्दे गणाधिपम्। शिवशक्ति समायुक्तौ लोकमङ्गलकारकौ गणेश शम्भुदेवौ तौ पालयेतां ममानिशम्। यत्र शम्भुः सदा देवो यत्र विघ्नेश्वरः प्रभुः तत्र सिद्धिर्ध्रुवा लक्ष्मी शान्तिरानन्द एव च। गणेश शिववन्दनां भक्त्या यः श्रद्धयान्वितः पठे शृणोते नित्यं स्यात् तस्य कल्याणमक्षयम्। शिवं देवं वन्दे भक्तवत्सलौ ययो कृपाकटाक्षेण सिद्धिर्भवति नित्यशः कर्पूरगौरदेहं तं गजाननमनुत्तमम्। एकचित्तेन यो ध्यायेत् तस्य सौख्यं विवर्धते। शूलपाणिं कृपामूर्तिं सिद्धिबुद्धिप्रदायकं गणेश शिव संयुक्तं हृदि नित्यं भजाम्यहम्। कैलासनिलयं शम्भुं मूषकवाहनं प्रभुं भक्तरक्षापरो नित्यं वन्दे देवो दयानिधि। शिवगणेशयोर्भक्त्या गीयते या शुभा स्तुतिः।
सा ददातु सुखं शान्तिम् आयुरारोग्यसम्पदः इयं गणेश शिववन्दना भक्तिभावसम्बन्धिता श्रद्धया कीर्तिता नित्यं मङ्गलं सर्वदा ददात्। श्रीगणेशं महावीर्यं शम्भुपुत्रं दयानिधिम् वन्दे सिद्धिप्रदं देवं भक्ताभीष्टफलप्रदम्। वक्रतुण्डं महाकायं नीलकण्ठप्रियात्मजं शिवपादार्चनरतं सर्वविघ्नविनाशकम्। नमः शिवाय शान्ताय चन्द्रशेखरधारिणे गङ्गाधराय देवाय भक्तानुग्रहकारिणे गौरीनाथं महेशानं त्रिलोकेशं कृपानिधिं गणनाथ समायुक्तं वन्दे मोक्षप्रदायकम्। शम्भुं गणपतिं देवं मातरं पार्वतीं शुभाम् एकभावेन यो ध्यायेत् तस्य सिद्धिर्न संशयः। सिन्दूरारुणवक्त्रं तं मोदकप्रियमेव च शिवहृद्यानन्ददातारं वन्दे विघ्नविनाशकम्। त्रिनेत्रं वृषभारूढं नागयज्ञोपवीतिनं डमरुनादसन्तुष्टं नित्यं शम्भुमुपास्महे। गणेशः शिवसङ्गी च भक्तपालनतत्परः यस्य स्मरणमात्रेण दुःखजालं प्रणश्यति। कैलासशिखरे रम्ये देवदेवं महेश्वरम् गणनाथ समायुक्तं भजे भक्तिपरायणः। शिवगणेशौ करुणाकरौ भक्तवत्सल विग्रहौ विद्यां बुद्धिं शुभं सौख्यं ददातां मे दिने दिने। भस्माङ्गरागभूषं तं नागहारविभूषितं गणनाथेन सहितं शम्भुं वन्दे कृपानिधिम्। लम्बोदरं महाप्राज्ञं गौरीहृदयनन्दनं शिवभक्ति परं देवं नित्यं वन्दे गणाधिपम्। शिवशक्ति समायुक्तौ लोकमङ्गलकारकौ गणेश शम्भुदेवौ तौ पालयेतां ममानिशम्। यत्र शम्भुः सदा देवो यत्र विघ्नेश्वरः प्रभुः तत्र सिद्धिर्ध्रुवा लक्ष्मी शान्तिरानन्द एव च। गणेश शिववन्दनां भक्त्या यः श्रद्धयान्वितः पठे शृणोते नित्यं स्यात् तस्य कल्याणमक्षयम्। शिवं देवं वन्दे भक्तवत्सलौ ययो कृपाकटाक्षेण सिद्धिर्भवति नित्यशः कर्पूरगौरदेहं तं गजाननमनुत्तमम्। एकचित्तेन यो ध्यायेत् तस्य सौख्यं विवर्धते। शूलपाणिं कृपामूर्तिं सिद्धिबुद्धिप्रदायकं गणेश शिव संयुक्तं हृदि नित्यं भजाम्यहम्। कैलासनिलयं शम्भुं मूषकवाहनं प्रभुं भक्तरक्षापरो नित्यं वन्दे
स्तुतिः सा ददातु सुखं शान्तिम् आयुरारोग्यसम्पदः इयं गणेश शिववन्दना भक्तिभावसम्बन्धिता श्रद्धया कीर्तिता नित्यं मङ्गलं सर्वदा ददात्। श्रीगणेशं महावीर्यं शम्भुपुत्रं दयानिधिम् वन्दे सिद्धिप्रदं देवं भक्ताभीष्टफलप्रदम् वक्रतुण्डं महाकायं नीलकण्ठप्रियात्मजं शिवपादार्चनरतं सर्वविघ्नविनाशकम् नमः शिवाय शान्ताय चन्द्रशेखरधारिणे गङ्गाधराय देवाय भक्तानुग्रहकारिणे गौरीनाथं महेशानं त्रिलोकेशं कृपानिधिं गणनाथ समायुक्तं वन्दे मोक्षप्रदायकम् शम्भुं गणपतिं देवं मातरं पार्वतीं शुभाम् एकभावेन यो ध्यायेत् तस्य सिद्धिर्न संशयः सिन्दूरारुणवक्त्रं तं मोदकप्रियमेव च शिवहृद्यानन्ददातारं वन्दे विघ्नविनाशकम् त्रिनेत्रं वृषभारूढं नागयज्ञोपवीतिनं डमरुनादसन्तुष्टं नित्यं शम्भुमुपास्महे गणेशः शिवसङ्गी च भक्तपालनतत्परः यस्य स्मरणमात्रेण दुःखजालं प्रणश्यति कैलासशिखरे रम्ये देवदेवं महेश्वरं गणनाथ समायुक्तं भजे भक्तिपरायणः शिवगणेशौ करुणाकरौ भक्तवत्सल विग्रहौ विद्यां बुद्धिं शुभं सौख्यं ददातां मे दिने दिने भस्माङ्गरागभूषं तं नागहारविभूषितं गणनाथेन सहितं शम्भुं वन्दे कृपानिधिम् लम्बोदरं महाप्राज्ञं गौरीहृदयनन्दनं शिवभक्ति परं देवं नित्यं वन्दे गणाधिपम् शिवशक्ति समायुक्तौ लोकमङ्गलकारकौ गणेश शम्भुदेवौ तौ पालयेतां ममानिशम् यत्र शम्भुः सदा देवो यत्र विघ्नेश्वरः प्रभुः तत्र सिद्धिर्ध्रुवा लक्ष्मी शान्तिरानन्द एव च गणेश शिववन्दनां भक्त्या यः श्रद्धयान्वितः पठे शृणोते नित्यं स्यात् तस्य कल्याणमक्षयम् शिवं देवं वन्दे भक्तवत्सलौ ययो कृपाकटाक्षेण सिद्धिर्भवति नित्यशः कर्पूरगौरदेहं तं गजाननमनुत्तमम् एकचित्तेन यो ध्यायेत् तस्य सौख्यं विवर्धते शूलपाणिं कृपामूर्तिं सिद्धिबुद्धिप्रदायकं गणेश शिव संयुक्तं हृदि नित्यं भजाम्यहम् कैलासनिलयं शम्भुं मूषकवाहनं प्रभुं भक्तरक्षापरो नित्यं
स्तुतिः सा ददातु सुखं शान्तिम् आयुरारोग्यसम्पदः इयं गणेश शिववन्दना भक्तिभावसम्बन्धिता श्रद्धया कीर्तिता नित्यं मङ्गलं सर्वदा ददात्। श्रीगणेशं महावीर्यं शम्भुपुत्रं दयानिधिम् वन्दे सिद्धिप्रदं देवं भक्ताभीष्टफलप्रदम् वक्रतुण्डं महाकायं नीलकण्ठप्रियात्मजम् शिवपादार्चनरतं सर्वविघ्नविनाशकम् नमः शिवाय शान्ताय चन्द्रशेखरधारिणे गङ्गाधराय देवाय भक्तानुग्रहकारिणे गौरीनाथं महेशानं त्रिलोकेशं कृपानिधिं गणनाथ समायुक्तं वन्दे मोक्षप्रदायकम् शम्भुं गणपतिं देवं मातरं पार्वतीं शुभाम् एकभावेन यो ध्यायेत् तस्य सिद्धिर्न संशयः सिन्दूरारुणवक्त्रं तं मोदकप्रियमेव च शिवहृद्यानन्ददातारं वन्दे विघ्नविनाशकम् त्रिनेत्रं वृषभारूढं नागयज्ञोपवीतिनम् डमरुनादसन्तुष्टं नित्यं शम्भुमुपास्महे गणेशः शिवसङ्गी च भक्तपालन तत्परः यस्य स्मरणमात्रेण दुःखजालं प्रणश्यति कैलासशिखरे रम्ये देवदेवं महेश्वरम् गणनाथ समायुक्तं भजे भक्तिपरायणः शिवगणेशौ करुणाकरौ भक्तवत्सल विग्रहौ विद्यां बुद्धिं शुभं सौख्यं ददातां मे दिने दिने भस्माङ्गरागभूषं तं नागहारविभूषितम् गणनाथेन सहितं शम्भुं वन्दे कृपानिधिम् लम्बोदरं महाप्राज्ञं गौरीहृदयनन्दनम् शिवभक्ति परं देवं नित्यं वन्दे गणाधिपम् शिवशक्ति समायुक्तौ लोकमङ्गलकारकौ गणेश शम्भुदेवौ तौ पालयेतां ममानिशम् यत्र शम्भुः सदा देवो यत्र विघ्नेश्वरः प्रभुः तत्र सिद्धिर्ध्रुवा लक्ष्मी शान्तिरानन्द एव च गणेश शिववन्दनां भक्त्या यः श्रद्धयान्वितः पठे शृणोते नित्यं स्यात् तस्य कल्याणमक्षयम् शिवं देवं वन्दे भक्तवत्सलौ ययो कृपाकटाक्षेण सिद्धिर्भवति नित्यशः कर्पूरगौरदेहं तं गजाननमनुत्तमम् एकचित्तेन यो ध्यायेत् तस्य सौख्यं विवर्धते शूलपाणिं कृपामूर्तिं सिद्धिबुद्धिप्रदायकम् गणेश शिव संयुक्तं हृदि नित्यं भजाम्यहम् कैलासनिलयं शम्भुं मूषकवाहनं प्रभुं भक्तरक्षापरो नित्यं
शुभा स्तुतिः सा ददातु सुखं शान्तिम् आयुरारोग्यसम्पदः इयं गणेश शिववन्दना भक्तिभावसमन्विता श्रद्धया कीर्तिता नित्यम् मङ्गलं सर्वदा तदा